श्रीकामाक्षि मनोजमन्दहसित ज्योतिष् प्रभो हे तव वेदच्छ्वेदिम सार्वभौमचरणि प्राकल्प्यमप्येयुषि चन्द्रोऽयं युवराजतां कलयते चेडीतुरं चन्द्रिका सुत्ता सा च सुदाजरी सहचरी साधर्म्यमालपथे ज्योत्स्ना किं धनुते फलं धनुमता औषण्यप्रसान्धिं विना त्वन्मन्दस्मितरोषि सा धनुमतां कामाक्षिरोषिष्णुना सन्दाभो विनिवार्यते नववसः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां किमरुचः कान्त्यैव सन्तुष्यते ज्योत्स्नारोषिरभिप्रदोषसमयं प्राप्यैव सम्पथ्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाच्यास्मितधीदिदेर्भिसतिमा नैसर्गिगोपासते प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षी ममक्षिणोतु ममता वैसक्षणीमक्ष्यतां यद्भीद्यैव निलीयते हिमकरो मेघोदरे सुप्तिका गर्भे मौक्तिकमण्डली ससरसि मध्ये मृणाली ससा हेरम्बे च गुहे सहर्षपरितं वात्सल्यमङ्कुरयत् मारद्रोहिणी पूरुषे सकभुवं प्रेमाङ्गुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदक्त्यमुत्तालयत् कामाक्षीस्मितमञ्जसा तव कथं कारं मया गत्यते संहृद्वद्विजराजगोप्यभृद्भिरतं कुर्वन् त्विजै सङ्गमं वाणीभत्तदिदूरकोऽपि सततं तत्साहाचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् बध्यौ पशूनां व्रतिं श्रीकामाक्षी तव स्मितामृतरस छन्दोमयि स्पन्दताम् श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्गुरप्रक्रमं नित्यं यप्रकटीकरोति सहजा मुन्नित्रयन्माधुरीं तत्ता तृप्तव मन्दहासमहिमा मादकदं मानितां तन्मूर्त्रासुरनिम्नकां च कलिमां इन्दोच्चतां निन्दति ये माधुर्यविहारमण्डभुवो ये शैत्यमुत्राकरा ये वै सत्यदशा विशेषशुभकाः ते मन्दहासाङ्कुरा कामाक्ष्या स गजं गुणत्रयमिदं पर्यायद कुर्वतां वाणी कुम्भनडम्बरे च हृदये कीर्तिप्ररोहे समे कामाक्ष्या मृदुलस्मितां सुनिकर दाक्षान्धके वीक्षणे मन्दा च ग्रहिला हिमत्युदिमयो काक्षेपदीचाङ्कुराः दाक्ष्यं वक्ष्मलयन्दुमाक्षिककुट द्राक्षाभवं वाशु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्राचालयेयुर्मनः जात्या शीतलशीतलानि मधुरान् एतानि भूतानि ते गङ्गानीव भयांसि देवि पटलान् यल्पस्पिदज्योतिषां येन भङ्गपरम्परामलिनितां एकाम्रनाथप्रिये व्रञ्जानात्सुतरां मदीयदिशनां प्रक्षालयन्दुक्षणा।